अथ 50तमोऽध्यायः। कन्याराशेः उत्तराफल्गुनी-नक्षत्रस्य तृतीयचरणम्। शिव उवाच पुरे वै पट्टने देवी तैलकारो वसत्पुरा। महाधनाढ्यो वै देवी कोटिद्रव्येन संयुतः। तस्य च स्त्रीद्वयं चासीत् ज्येष्ठायां वै विषं ददौ। कनिष्ठा च गृहे तस्य गृहिणी धर्मचारिणी। एवं बहुगते काले तैलकारस्य वै शिवे मरणं तस्य वै जातं यमदूतैर्यमाज्ञया। महाकटाह नरके निक्षिप्तश्च सुदारुणे। तत्रापि बहुधा पीडां नानानरकयातनाम्। 30,000 वै वर्षं तीव्रं दुःखमजायत। भुक्तं नरकजं दुःखं योनिं सर्पस्य वै शिवे। गृध्रत्वं कुक्कुटत्वं वै द्वे योनिं च तदागतः। मानुषस्य च वै योनिं जातः खलु वरानने। धनधान्यसमायुक्तो गुणज्ञो ज्ञानवानपि। ततो वै तस्य मरणं गङ्गायां देव्यजायत। तत्फलेन महादेवी मानुषो धनवानभूत्। तैलकारश्च यत्पूर्वं ज्येष्ठायै च विषं ददौ। तत्पापेनैव भो देवी पुत्रो नैव प्रजायते। बहुरोगेण संयुक्तो भार्या कष्टयुता सदा। अथ शान्तिं प्रवक्ष्यामि शृणु देवी सविस्तराम्। गृहवित्ताष्टमं भागं पुण्यकार्यं करोतु सः। गायत्रीमूलमन्त्रेण लक्षजाप्यं च कारयेत्। हवनं तद्दशांशेन मार्जनं तर्पणं तथा। त्रयम्बकेति च मन्त्रेण दशायुतजपं पुनः। दशवर्णा ततो दानं कूष्माण्डं रत्नसंयुतं। काश्यां वै ग्रहणे दद्यात् पत्न्या सार्धं वराणने। कार्तिके माधवे माघे प्रातस्नानं समाचरेत्। तिलधेनुं ततो दत्त्वा सद्यः पापात् प्रमुच्यते। एवं कृतेन सन्देहो वंशलाभो भवेत् ध्रुवम्। कन्यका जननी चापि सापि पुत्रवती भवेत्। मृतवत्सा लभेत् पुत्रं चिरञ्जीविनमुत्तमम्। रोगात् प्रमुच्यते शीघ्रं ज्वरो नैव प्रजायते। इति 50तमोऽध्यायः।